घोर कष्टोद्धरण स्तोत्र. श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्य क्लेशहारीन् सुकीर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते. त्वं नो माता त्वं पिताप्तो दीपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते. पापं तापं व्याधिम्याधिं च दैन्यं भीतिं क्लेशं त्वं हाराशु त्वदन्यं त्रातारं नो वीक्ष ईशास्तजुर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते. नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टदुद्धरास्मान् नमस्ते. धर्मे प्रीतिं सन्मतिं देव भक्तिं सत्संगाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टदुद्धारास्मान् नमस्ते. श्लोक पंचकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियतो भक्त्या शशिदत्तप्रियो भवेत्. इति श्रीमद्वासुदेवानंद सरस्वती कृतं घोरकष्टोद्धरण स्तोत्रं संपूर्णम्.